हरि ओम। श्रूयते श्रूयते खलु? आं श्रूयते। ओम। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। द्रष्टुं शक्यते खलु स्क्रीन्? द्रष्टुं शक्यते सर्वैः? आं महोदय। पूर्वस्मिन् वर्गे अस्माभिः भूमिकारूपेण व्याकरणशब्दस्य व्युत्पत्तिः पुनः माहेश्वरसूत्राणि दृष्टवन्तः। अरे, कति माहेश्वराणि सूत्राणि वर्तन्ते? माहेश्वराणि सूत्राणि चतुर्दशानि। चतुर्दश। दशानि इति न हाँ, भवति। चतुर्दश। चतुर्दश माहेश्वरसूत्राणि। कः वक्तुं शक्नोति चतुर्दश माहेश्वरसूत्राणि? अहम् उक्तवान् कण्ठस्थीकर्तव्यानि चतुर्दश माहेश्वरसूत्राणि। अवश्यमेव कण्ठस्थीकरणं कर्तव्यम्। अस्तु, चतुर्दश माहेश्वराणि सूत्राणि वदतु। जयश्री महोदय श्रूयते? जयश्री महोदय आं महोदय। वदतु भवती। ऐ उन् रि लिक् ए ओङ् ऐ औज् हय वरट् लन् य वा ओ ना नम् झ भै घ ढ धस् ज ब ग ड दस् ख फ छ ठ थ च ट तप क पै श ष सर हल्। सम्यक्। अन्यः कोऽपि वक्तुमिच्छति? श्रिया घोष वदतु। आं महोदय। ऐ उन् रि लिक् ए ओङ् ऐ औच् हय वरट् लन् ञमगणनं झभञ् घढधश् जबगडदश् खफछठथ चटतौ कपये शसर् हल्। एवं सम्यगस्ति। तर्हि माहेश्वरसूत्राणां किं प्रयोजनमुक्तम्? एतेषां चतुर्दश सूत्राणां वदतु। अनादिसंज्ञानार्थम्। अणादिसंज्ञासिद्ध्यर्थम्। तत्र अण्संज्ञा कुत्र भवति? अण्संज्ञा नाम कथम् अण्संज्ञा भवति? अण् इति सूत्रे इति संज्ञा किं सूत्रम्? पूर्ववर्ती न नकार अण् इति सूत्रे अण् इति सूत्रमस्ति वा? आमां सूत्रमस्ति ऐ ऊर्। अण् इति सूत्रं नास्ति। अयु इति सूत्रे अन्त्यो इति संज्ञा का नकारेण सह नकारेण सह अकारं स्वीकृत्य अण् इति संज्ञा भवति। एवं। तर्हि अण् इति या संज्ञा अस्ति तस्य कश्चित् नाम अस्ति, किञ्चित् नाम अस्ति। किं नाम? अण् इति या संज्ञा तस्य किं नाम? प्रत्याहारः। प्रत्याहारः।
अण् इति एकः प्रत्याहारः। अवगतम्? तर्हि प्रत्याहार एवं अन्यः प्रत्याहारः कथं भवति? यथा औक्, औक् इति प्रत्याहारः कथं भवति वक्तुं शक्नोति? औक्, औक् इति प्रत्याहारः कस्मात् वर्णात् कियत् पर्यन्तं सिद्ध्यति? औक् इति प्रत्याहारः दृष्ट्वा वक्तुं शक्नोति? वदतु। अकारात् न, एवं न आयुर् वक्तव्यं। कुत्र? एवं सूत्रे कुत्र अस्ति तत् उक्त्वा वक्तव्यं। वदतु। ऋक् नाम अयुण् इति सूत्रे अकारात् ऋलृक् अयुण् सूत्रे ककार पर्यन्तम् औक् इति प्रत्याहारः। एवं वक्तुम् इष्यति? आम्। तर्हि तत्र अक् प्रत्याहारे के वर्णाः आगच्छन्ति? वदतु। अ इ उ ऋ लृ। अ इ उ ऋ लृ एते वर्णाः एवमस्ति। एवं प्रकारेण किम् अत्र भवति? यथा अच् इति प्रत्याहारः भवति। अच् प्रत्याहारे के वर्णाः आगच्छन्ति? स्वरवर्णाः। एवं हल् इति प्रत्याहारे व्यञ्जनवर्णाः आगच्छन्ति। एवं बहवः प्रत्याहाराः तत्र साधयितुं शक्यन्ते। सूत्रे यथा आगमिष्यन्ति तथैव अस्माभिः पश्यामः। अस्तु, तत्र अत्र कश्चित् प्रश्नः अस्ति वा? पूर्वस्मिन् वर्गे अथवा अत्र प्रत्याहारविषये माहेश्वरसूत्रविषये वा प्रश्नः अस्ति वा कस्यचित्? अस्तु महोदय, आम्। एकं प्रश्नम् अभवत्। एकः प्रश्नः। एकः प्रश्नः अभवत्। वदतु। हल् हकार हकार हल् अपि हल् प्रत्याहारे अपि हयवरट् प्रत्याहारे अपि दृश्यते। तो हल् किमर्थं तत्र तत्र सूत्रम् आगच्छति चेत् पश्यामः। तत्र किमस्ति? हयवरट् इति सूत्रे हकारात् आरभ्य जबगडदश् इति यत् शकार अस्ति तत्पर्यन्तं हश् इति एकः प्रत्याहारः सूत्रे उक्तः। अवगतं? हश् इति प्रत्याहारः अस्ति। सूत्रम् आगच्छति हसि च इति सूत्रम् अस्ति सन्धिप्रकरणे। हसि च, तत्र हश् इति प्रत्याहारः निर्दिष्टः। अतः तत्र किम् उक्तं? हश् इति प्रत्याहारे हयवरट् इत्यतः जबगडद एते वर्णाः तत्र, नाम एतावत् पर्यन्तं वर्णाः तत्र अपेक्षिताः। अतः तत्र हयवरट् सूत्रे हकारः निर्दिष्टः। परन्तु पुनः हल् इति सूत्रे हकारः किमर्थं पठितः? हल् इति एकः प्रत्याहारः अस्ति। अर्थात् सूत्रे हश् इति एकः प्रत्याहारः अस्ति, पुनः हल् इति एकः प्रत्याहारः अस्ति, भिन्नः भिन्नः प्रत्याहारः। एवं हश् इति प्रत्याहारस्य पुनः हल् इति पृथक् प्रत्याहारस्य सूत्रे दृष्टत्वात् तत्र पारद्वयं हकारः पठितः। श्रूयते? श्रूयते? एतेन कः लाभः? एतेन एकदा जवगडदश् इत्यत्र हश् इति प्रत्याहारे केचित् वर्णाः तत्र आगच्छन्ति, पुनः ततः अधिकवर्णान् स्वीकर्तुं तत्र हल् इति सूत्रे पुनः हकारं पठितवान्। तेन सर्वान् अपि व्यञ्जनवर्णान् हल् इति प्रत्याहारेण स्वीकारः भवति। अवगतम्? अर्थात् हल् इति प्रत्याहारे यथा सर्वे व्यञ्जनवर्णाः आगच्छेयुः, तस्मात् हल् इति सूत्रे हकारः पठितः। पुनः हश् इति प्रत्याहारे यथा सर्वे व्यञ्जनवर्णाः नागच्छन्तु, किन्तु केचिदेव, यथा हय वर इत्येवम् आरभ्य जब गडद एतावदेव पर्यन्तं यथा स्युः, तस्मात् तत्र हश् इति प्रत्याहारः, अतः पूर्वहकारः।
अस्तु, अन्यः कश्चित् प्रश्नः अस्ति वा? तर्हि महेश्वरसूत्राणि पुनः तत्र कथं प्रत्याहारनिर्माणं भवति, प्रत्याहारे के वर्णाः तत्र आगच्छन्ति, ईत् वर्णाः तत्र प्रत्याहारमध्ये, नाम प्रत्याहारे ये वर्णाः तत्र ईत् संज्ञकवर्णस्य गणना भवति न वा, प्रत्याहारे ईत् संज्ञकवर्णस्य ग्रहणं भवति न वा, किं पठितम्? प्रत्याहारे इति वर्णस्य ग्रहणं न भवति। ग्रहणं न भवति, अवगतम्? एते विषयाः अस्माभिः दृष्टाः। अस्तु, इतः परम् एकः मुख्यः विषयः अस्ति वर्णानाम् उच्चारणस्थानानि इत्यपि अवगन्तव्यं, सन्धि सूत्राणि ज्ञातुं। नाम अकारादि स्वरवर्णाः पुनः हकारादि व्यञ्जनवर्णाः ये सन्ति, एते वर्णाः मुखे कुत्र उच्चारणं भवति, एतेषां मुखे कुत्र उच्चारणं भवति इति ज्ञातव्यमस्ति। किमर्थं तत्र यद्यपि अस्माभिः सामान्येन मुखेन एव वर्णानाम् उच्चारणं क्रियते, तथापि तत्रापि मुखमध्ये किमस्ति, भिन्न उच्चारणस्थानानि सन्ति, ततः एव भिन्न वर्णानाम् उच्चारणं क्रियते। इदं संज्ञाप्रकरणे तत्र सिद्धान्तकौमुद्याम् अथवा लघुसिद्धान्तकौमुद्यां भवद्भिः द्रष्टुं शक्यते। अत्र ततः एव केवलं वर्णानाम् उच्चारणस्थानानि अस्माभिः पठ्यते। यथा किमस्ति, अकुह प्रथममस्ति अकुह विसर्जनीयानां कण्ठः। तर्हि इदं किमस्ति, वर्णानाम् उच्चारणस्थानानि। प्रथमम् उच्यते, वाक्यमस्ति अकुह विसर्जनीयानां कण्ठः, अर्थात् अत्र किम् उच्चारणस्थानं निर्दिष्टम्? अस्मिन् वाक्ये उच्चारणस्थानं किमस्ति दृष्ट्वा? कण्ठः। कण्ठः एकः उच्चारणस्थानमस्ति, अवगतम्? तर्हि केषां वर्णानाम् उच्चारणस्थानं कण्ठः? तद्वदति अकुह विसर्जनीयानाम्। इदं षष्ठी बहुवचनमस्ति। अकुह विसर्जनीयानां वर्णानाम् उच्चारणस्थानं कण्ठः इति सम्पूर्णं वाक्यम्। तर्हि तत्र के शब्दाः आगच्छन्ति? अ, उ, ह विसर्जनीय। एवं अ नाम अवर्ण, अवर्णस्य नाम, एवं यदि पृथक् पृथक् कृत्वा वदामः तर्हि अवर्णस्य उच्चारणस्थानं कण्ठः। एवं कु इत्यस्य अपि उच्चारणस्थानं कण्ठः अस्ति। अधुना प्रश्नः भवति, क वर्णस्तु पठितः, कु इति कुत्र आगतं? कु नाम कः? ज्ञायते वा? कु इति शब्दस्य अर्थः? वर्गस्य ग्रहणं भवति। आम्, तत्र कु नाम क वर्गः, अवगतम्? एवं तत्र संस्कृतव्याकरणे पञ्चवर्गाः सन्ति। क, च, ट, त, प। तं वर्गं निर्दिष्टुं, तत्र क वर्गं निर्दिष्टुं कु इति उच्यते, अवगतं? कु नाम क वर्गः। तर्हि च वर्गं निर्दिष्टुं किं वक्तव्यं? चु इति। चु नाम च वर्गः। कु, चु, टु, तु, पु। एवं पञ्चवर्गाः तत्र सन्ति व्याकरणे। किमुक्तं? कु, चु, टु, तु, पु। एते पञ्चवर्गाः। अतः कु नाम क वर्गः। तर्हि अवर्णस्य पुनः क वर्गस्य, तर्हि क वर्गे के वर्णाः सन्ति? क वर्गे क, ख, ग, घ, ङ एते पञ्चवर्णाः क वर्गीयाः। तर्हि अवर्णस्य, क वर्गस्य, पुनः ह नाम हकारस्य, पुनः किमस्ति? विसर्जनीय। विसर्जनीय शब्दस्य विसर्गः इत्यर्थः। विसर्ग शब्दस्यैव पर्यायः
अस्ति विसर्जनीयः। एवं अवर्णस्य कवर्गस्य भवर्णस्य पुनः विसर्गस्य उच्चारणस्थानं किमस्ति? कण्ठः। अवगतम्? प्रथमवाक्यस्य अर्थः अवगतः? आं महोदय। महोदय। एवं द्वितीयं वाक्यं किमस्ति दृष्ट्वा पठतु। ततः अधः किमस्ति? इचु यशानं तालु। तालु इति नपुंसकलिङ्गं शब्दः अस्ति। इचु यशानं तालु अर्थात् अत्र किमस्ति तर्हि? इ नाम इ वर्ण, चु नाम किमुक्तं? च वर्गः, पुनः य अन्तस्थ य वर्ण, पुनः श, श नाम अत्र किमस्ति? तालव्य श। तर्हि इ नाम इकारस्य, च वर्गस्य, यकारस्य, पुनः शकारस्य किमस्ति उच्चारणस्थानं? तालु। अवगतम्? एवं ततः परं किमस्ति वाक्यम्? ऋटुरषाणां मूर्धा। ऋटुरषाणां मूर्धा। अस्तु, तर्हि अस्य अर्थः किं भवति वदतु? ऋकार टवर्ग वर्णः ट ठ ड ढ ण र श मूर्धन्य श एवं ण। न न न, ण इति नास्ति, तत्तु षष्ठी बहुवचने हाँ हाँ रूपं भवति। शान हाँ शान अवगतं? ट किं ठ ड भवति? ढ ण अतः अत्र समासः अस्ति ऋटुरष, एतेषां समासे ऋटुरषाः। यथा किं भवति? रामः शब्दस्य बहुवचने किं भवति? रामाः। तर्हि रामस्य षष्ठ्यां रामस्य तस्य बहुवचने किं भवति? रामाणाम्। एवम् अत्रापि ऋटुरषाणाम्। अवगतम्? नाम तत्र पृथक् पृथक् कृत्वा यदि वदामः, ऋकारस्य, ट वर्गस्य, रेफस्य, पुनः शकारस्य उच्चारणस्थानं मूर्धा। अवगतम् वाक्यस्य अर्थः? आम् महोदय। अस्तु, ततः परं किं वाक्यमस्ति वदतु? आमां वदतु। सर्वैः प्रयत्नः करणीयः। एकः एव सर्वदा वदेत् इति नास्ति, सर्वैः वक्तव्यं खलु? वदतु। ऋतुनसानां दन्तः अर्थात् ऋकारस्य, तवर्गस्य, लकारस्य च उच्चारणस्थानं दन्तः भवति। एकः वर्णः त्यक्तः भवति सकारस्य। सकारस्य। अस्तु, तर्हि ऋकारस्य, तवर्गस्य, लकारस्य, पुनः सकारस्य उच्चारणस्थानम् अस्ति दन्तः। तथा अस्ति उपपद्मानीयानाम् ओष्ठौ। उपपद्मानीयानाम् ओष्ठौ नाम उ अर्थात् उवर्णः, पुनः पु, पु नाम पवर्गः, पुनः किमस्ति अत्र उ पु उपध्मानीय। उपध्मानीय इत्यत्र एकः शब्दः अस्ति। किमस्ति? उपध्मानीय। उपध्मानीय इति तत्र सन्धौ प्रकरणे आगमिष्यति। सन्धिप्रकरणे उपध्मानीय नाम कः? कश्चित् वर्णः अस्ति उपध्मानीयः। अस्तु, तर्हि उकारस्य, पवर्गस्य, पुनः उपध्मानीयस्य वर्णस्य उच्चारणस्थानम् अस्ति ओष्ठौ। अवगतम्? किमर्थम् ओष्ठद्वयमस्ति, अतः द्विवचने ओष्ठौ इति। अर्थात् उकारस्य पवर्गीयवर्णाः पुनः उपध्मानीय एतेषां वर्णानाम् उच्चारणे ओष्ठयोः प्रयोगः भवति। यथा पश्यतु, उ इत्युच्यते चेत् किं भवति? ओष्ठयोः प्रयोगः क्रियते। उ पुनः किमस्ति? प, फ, ब भवति खलु? ओष्ठयोः प्रयोगः। अतः ओष्ठौ एतेषाम् उच्चारणस्थानम्। अस्तु, ततः परं किमस्ति पठतु।
यमगणनानां नासिका च। यमगणनानां नासिका च। अत्र सर्वेषाम् अनुनासिकवर्णानां निर्दिष्टः वर्गीय पञ्चमवर्णः ये य म ग ण न एतेषां वर्णानां नासिका अस्ति उच्चारणस्थानम्। अवगतम्? अत्र पश्यतु एकः विशेषः अस्ति। प्रश्नः उद्भावितः वा भवतां मनसि? यतोहि पश्यतु ईचु यशानां तालु रीटु रसानां मूर्धा ऋतु लसानां दन्ताः उपु पद्मान्यानाम् ओष्ठु एतस्मिन् वाक्ये एतेषु वाक्येषु किम् आगतम्? क वर्ग प वर्ग च वर्ग सर्वेपि वर्गाः अत्र आगताः खलु। तर्हि अकुह विसर्जनीयानां कण्ठः अत्र किम् उक्तं? क वर्गस्य उच्चारणस्थानं किम् उक्तं? कण्ठः। तर्हि क वर्गे क ख ग घ ङ ङकारः आगच्छति खलु क वर्गे अन्तिमवर्णः। एवं च वर्गे अपि अन्तिमवर्णः आगच्छति ञकारः, ट वर्गे आगच्छति णकारः। तर्हि पञ्चमवर्णानां नाम वर्गे वर्गीय पञ्चमवर्णानाम् उच्चारणस्थानं तु तत्र कण्ठः तालु मूर्धा एते भवन्ति। तर्हि पुनः अत्र पृथग् रूपेण यमगणनानां नासिका इति उक्तं खलु। अवगम्यते? आम्। किमर्थम्? अतः अत्र उच्यते नासिका च। पश्यतु अत्र एव वाक्ये केवलं चकारस्य प्रयोगः अस्ति। तस्य अर्थः भवति वर्गीय पञ्चमवर्णानां वर्गस्य यः उच्चारणस्थानम् अस्ति यत् तत्तु अस्ति तेन सह नासिकास्थानमपि भवति। अर्थात् कवर्गस्य अन्तिमवर्णः कः अस्ति? पञ्चमवर्णः ङकारः। ङ। तर्हि तस्य ङकारस्य कण्ठेन सह नासिका इति उच्चारणस्थानम्। अवगतम्? कण्ठेन सह नासिका अस्ति। एवं तवर्गे किमस्ति? त थ द ध न नकारः। नकारस्य उच्चारणस्थानं दन्तेन सह, यतोहि तवर्गस्य दन्तः अस्ति, तर्हि नकारस्य दन्तेन सह नासिका इति भवति। अवगतम्? यतोहि वर्गे पञ्चमवर्णाः ये सन्ति य म ग ण न एते सर्वे वर्णाः किमस्ति? नासिकया उच्चार्यन्ते। अतः एतेषां नासिका अस्ति उच्चारणस्थानमपि। अतः अनुनासिकवर्णाः सन्ति एते। अवगतम्? अनुनासिकवर्णः यः भवति सः मुखेन सह नासिकया उच्चार्यते। अतः वर्गीय पञ्चमवर्णानां तत्तत् स्थानेन सह नासिकास्थानमपि तत् उच्चारणस्थानं भवति। अवगतम्? अतः यदि प्रश्नः भवति यत् मकारस्य उच्चारणस्थानं किं, तर्हि किं वक्तव्यं? मकारस्य उच्चारणस्थानं किम्? ओष्ठौ नासिका च। एवम् ओष्ठौ नासिका च इति द्वयमपि वक्तव्यम्। अवगतम्? अतः अत्र च इति प्रयोगः कृतः। यमगणनानां नासिका च अर्थात् नासिका अपि एवम् अर्थः। यत्र बोधः न भवति तत्र अवश्यं प्रष्टव्यम्। ततः अस्ति किं वाक्यं वदतु? भवद्भिः एव वक्तव्यं। वदतु। एदैतः कण्ठतालु। एदैतोः कण्ठतालु अर्थात् अत्र अस्ति कण्ठतालु इति उच्चारणस्थानम् एकं। कण्ठतालु कस्य वर्णस्य? वदति एदैतोः नाम एकारस्य ऐकारस्य च। एकारस्य पुनः किमस्ति? औकारस्य। अवगतम्? एकारस्य ऐकारस्य च कण्ठतालु अस्ति। एदैतोः एत् ऐत् नाम एकारस्य ऐकारस्य एदैतोः। अत्र एत् एवं यत्
तकारः वा दकारः श्रूयते तत् केवलं तत्र असन्देहार्थमेव पठितः। अन्यथा किं स्यात्, ए ऐ इति मिलित्वा तत्र सन्धिः स्यात्। अतः स्पष्ट प्रत्यर्थम् एत् ऐत् एवम् उक्तम्, नाम एकारस्य ऐकारस्य। अवगतम्? अर्थात् एकारः ऐकारः एतयोः उच्चारणस्थानं भवति कण्ठतालु। अवगतम्? पुनः अस्ति उदौतोः कण्ठोष्ठम्, अर्थात् अत्र अस्ति ओकारस्य पुनः औकारस्य। ओदौतोः ओत् औत् नाम ओकारः औकारः। तर्हि पूर्वस्मिन् वाक्ये आगतम् एकारस्य ऐकारस्य च कण्ठतालु, अत्र आगतम् ओकारस्य औकारस्य च किमस्ति, ओकारस्य औकारस्य उच्चारणस्थानं किं लिखितम्, कण्ठस्थम्। कण्ठोष्ठम्। अर्थात् ओ इति वर्णः यदा उच्चार्यते ओ इति, तत्र पश्यतु ओ यथा भवति तत्र कण्ठतः अपि भवति, पुनः ओष्ठयोः अपि तत्र विकारः भवति। अतः ओ औ एतयोः वर्णयोः उच्चारणं कण्ठोष्ठम् इति भवति। स्पष्टम्? आं महोदय। तथा उच्यते किम्, ततः वाक्यं किमस्ति वदतु। वकारस्य दन्तोष्ठम्। वकारस्य दन्तोष्ठम्। इदं पवर्गीय वकारः नास्ति, इदम् अन्तस्थवर्ग व अन्तस्थवर्ण। वकारस्य दन्तोष्ठम्। ततः अस्ति जिह्वामूल्यस्य जिह्वामूलम्। जिह्वामूल्यम् इदमपि जिह्वामूल्यः अयमपि एकः कश्चित् वर्णः अस्ति। सन्धौ तस्य प्रयोगः भवति। यथा उपपद्मानीयानामोष्ठौ इत्यत्र उपध्मानीयः आगतः, तद्वदेव तत् समगोत्रीयः एकः वर्णः अस्ति जिह्वामूल्यः। तत् सन्धिप्रकरणे अस्माभिः दृश्यते। तर्हि जिह्वामूल्य इति वर्णस्य अस्ति उच्चारणस्थानं जिह्वामूलम्। ततः अस्ति नासिकानुस्वारस्य, अर्थात् अनुस्वार यथा विसर्गः आगतः तद्वत् अनुस्वारः वर्णः अस्ति अनुस्वारः, एवं अनुस्वारस्य उच्चारणस्थानमस्ति नासिका। अवगतम्? नासिकया अनुस्वारस्य उच्चारणं भवति इति अस्ति। सन्ति वर्णानाम् उच्चारणस्थानानि। इदमपि सर्वं कण्ठस्थी कर्तव्यम् अस्ति। यथा माहेश्वरसूत्राणि एवं वर्णानाम् उच्चारणस्थानानि अपि अवश्यमेव कण्ठस्थी कर्तव्यानि। अवगतं सर्वैः? आं महोदय। यतोहि वर्णानाम् उच्चारणस्थानं किमस्ति इति यदि कण्ठस्थी न क्रियते तर्हि तत्र झटिति सन्धि भवान् कर्तुं न शक्नोति। अस्तु, तर्हि सर्वमपि अत्र सर्वाणि अपि वाक्यानि दृष्ट्वा कश्चित् पठतु प्रथमतः। अकुह विसर्जनीयानां कण्ठः इचुयशानां तालु ऋतुरषाणां मूर्धा ऋतुलसानां दन्ताः उपपद्मानीयानाम् ओष्ठौ उपपद्मानीयानां पुनः उपपद्मानीयानाम् ओष्ठौ नानां नासिका च। एकमेकं दृष्ट्वा उच्चारयतु। नानां वदतु। नानां नासिका च। एदैतोः कण्ठतालु ओदौतः कण्ठस्थम्। ओदौतोः ओकार अस्ति, ओदौतोः कण्ठस्थम्। यकारस्य
दन्तुष्ठम् जिह्वामूलीयस्य जिह्वामूलम् नासिका अनुस्वारस्य एवं पुनः पुनः अभ्यासः कर्तव्यः। अवगतम्? अन्यः कश्चित् वदतु। यतोहि भवन्तः उच्चारणं कुर्वन्ति चेत् तत्र उच्चारणे क्लेशः अस्ति चेत्, दोषः अस्ति चेत् अथवा आवृत्त्या तत् सरलं भवति। अस्तु, अन्यः कोऽपि पठितुम् इच्छति वा? दृष्ट्वा एव वदतु, चिन्ता नास्ति। अकुह विसर्जनीयानां कण्ठ इचु यशानां तालु ऋटुरसानां मूर्धा लिटुलसानां दन्ताः उपु पद्मानीयानाम् ओष्ठौ यवओणानां नासिका च एदैतः कण्ठतालु ओदौतः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूल्यस्य जिह्वामूलं नासिका अनुस्वारस्य। एवं तर्हि सर्वेषां वाक्यानाम् अर्थः अवगतः? आम् महोदय। अधुना इदं किं कर्तव्यं मया उक्तं? कण्ठस्थी कर्तव्यमस्ति। यतोहि इदं कण्ठस्थी न क्रियते चेत् तत्र परं तत्र सन्धिप्रकरणे समस्या भविष्यति। अस्तु, तर्हि वर्णानाम् उच्चारणस्थानानि। पुनः एकः विषयः अपि अपेक्षते सन्धौ। यथा उच्चारणस्थानानि सन्ति वर्णानां, तथैव कश्चित् अन्यः विषयः अस्ति प्रयत्नः इति। वर्णानाम् उच्चारणे प्रयत्नः इति कश्चित् यत्नः भवति। नाम वर्णानाम् उच्चारणे यः यत्नः अपेक्षते सः यत्नः अथवा प्रयत्नः इति शब्देन उच्यते। तर्हि प्रत्येकं वर्णानां तत्र कश्चित् विशेषप्रयत्नः भवति, तस्य नाम अस्ति। कीदृशः प्रयत्नः? वर्णानां प्रयत्नः मुख्यतः द्विविधः अस्ति। आभ्यन्तरप्रयत्नः पुनः बाह्यप्रयत्नः। प्रयत्नः कतिविधः? द्विविधः। आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नश्च। अवगतम्? एवं आभ्यन्तरप्रयत्नः पुनः बाह्यप्रयत्नः इति द्विविधः अस्ति। तत्र पुनः आभ्यन्तरप्रयत्नः भवति पञ्चविधः। आभ्यन्तरप्रयत्नः पुनः पञ्चधा भवति। किं किं तत्र अस्ति लिखितं पश्यतु। तथा अधः स्पृष्टम्, ईषत् स्पृष्टम्, ईषद् विवृतं, विवृतं, संवृतं च इति पञ्च अभ्यन्तरप्रयत्नाः। कति अभ्यन्तरप्रयत्नाः? पञ्च अभ्यन्तरप्रयत्नाः। तर्हि किं किं वदतु? स्पृष्टम्, ईषद् स्पृष्टम्, ईषद् विवृतं, विवृतं, संवृतं चेति। एवं स्पृष्ट, ईषत् स्पृष्ट, ईषद् विवृत, विवृत, संवृतम् इति पञ्च अभ्यन्तरप्रयत्नाः सन्ति। एवं बाह्यप्रयत्नः कतिविधः? बाह्यप्रयत्नः एकादशधा अस्ति। बाह्यप्रयत्नः एकादशधा अस्ति। तत् किं किं? विवारः बाह्यप्रयत्नः अधुना तथा नापेक्षते, तथापि कुत्रचित् आगमिष्यति एकस्मिन् अथवा द्वित्रेषु स्थलेषु। तथापि तत् ज्ञातव्यमस्ति सामान्यरूपेण। बाह्यप्रयत्नः एकादशविधः अस्ति। किं? विवारः, संवारः, श्वासः, नादः, घोषः, अघोषः, अल्पप्राणः, महप्राणः, उदात्तः, अनुदात्तः, स्वरितश्चेति। विवारः, संवारः, श्वास, नाद, घोष, अघोष, अल्पप्राण, महप्राण, उदात्त, अनुदात्त, स्वरितश्चेति इति एकादशविध बाह्यप्रयत्नः। किं दृष्ट्वा पठतु।
बाह्यप्रयत्नाः विवारः विवार संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितः। पापड़ी महोदय श्रूयते? पापड़ी दास, पापड़ी महोदय। आं महोदय। श्रूयते? आम्। तत्र दृष्ट्वा पठतु एकवारं बाह्यप्रयत्नाः। विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितः। एवम्। इति अस्ति बाह्यप्रयत्नः। तर्हि प्रयत्नः द्विविधः, आभ्यन्तरप्रयत्नः बाह्यप्रयत्नश्चेति। तत्र आभ्यन्तरप्रयत्नः पञ्चविधः: स्पृष्टम्, ईषत् स्पृष्टम्, ईषद् विवृतं, विवृतं, संवृतं चेति। बाह्यप्रयत्नस्तु एकादशविधः, यथा विवारः, संवारः, श्वासः, नाद, घोष, अघोष, अल्पप्राण, महाप्राण, उदात्त, अनुदात्त, स्वरितश्चेति। अस्तु, तत्र अभ्यन्तरप्रयत्नः यत् पञ्चविध उक्तं, तर्हि स्पृष्टं प्रयत्नः केषां भवति इति तत्र पृथक् पृथक् तत्र वदति। नाम स्पृष्टम्, ईषत् स्पृष्टं, तर्हि स्पृष्टम् अभ्यन्तरप्रयत्नः केषां वर्णनं भवति, ईषत् स्पृष्टं केषां वर्णनं भवति, तत्र उच्यते स्पृष्टं प्रयत्नः स्पर्शानाम्। किमस्ति? स्पृष्टं प्रयत्नं स्पर्शानाम्। अर्थात् स्पर्शसंज्ञकवर्णानाम् अभ्यन्तरप्रयत्नः अस्ति स्पृष्टम्। अवगतम्? स्पृष्टं स्पर्शानाम्। ईषत् स्पृष्टम् अन्तस्थानम्, अर्थात् अन्तस्थ वर्णानाम् अभ्यन्तरप्रयत्नः ईषत् स्पृष्टम् अस्ति। पुनः ईषद् विपरीतम्। ईषद् विपरीतं केषां वर्णानाम्? ऊष्मणाम्। ऊष्मवर्णाः ऊष्मवर्णानाम् अस्ति ईषद् विपरीतम्। पुनः विपरीतं केषाम्? उच्यते स्वराणाम्, अर्थात् स्वरवर्णानाम् अभ्यन्तरप्रयत्नः अस्ति विवृतम्। पुनः संवृतम् इति अभ्यन्तरप्रयत्नः अस्ति ह्रस्वस्य अवर्णस्य प्रयोगे। तत्र एवं लिखितमस्ति, भवद्भिः द्रष्टुं शक्यते पुस्तके। ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं, प्रक्रियादशायां तु विपरीतम् एव इति वाक्यमस्ति सम्पूर्णम्। ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं, प्रक्रियादशायां तु विपरीतमेव। तस्य अर्थः भवति विपरीतं प्रयत्नः उक्तः स्वरवर्णानां, तर्हि सर्वेषां स्वरवर्णानाम् अभ्यन्तरप्रयत्नः विपरीतम् इति उक्तः। पुनः उच्यते ह्रस्व अवर्णः यः अस्ति सः अपि स्वरवर्णः, परन्तु तत्र एकः विशेषः अस्ति। किं? ह्रस्वस्य अवर्णस्य प्रयोगे यदा प्रयोगः क्रियते ह्रस्व अवर्णः, तदा तस्य अभ्यन्तरप्रयत्नः विपरीतं न भवति, तदा किं भवति? संवृतम्। अवगतं? केवलं ह्रस्वस्य वर्णस्य तदपि प्रयोगदशायाम् एव। प्रयोगदशायां नाम अस्माभिः यदा अ इति उच्चार्यते, प्रयोगे लिख्यते वा प्रयोगे वा, प्रयोग नाम उच्चारणम् अथवा लेखनम् उभयथा। तर्हि प्रयोगे ह्रस्व अवर्णं, केवलं ह्रस्व अवर्ण एव, न तु दीर्घ। ह्रस्वस्य अवर्णस्य तदपि प्रयोगदशायां किं भवति? अभ्यन्तरप्रयत्नः संवृतम्। अवगतम्? अन्तिमं यदस्ति संवृतं प्रयोगे ह्रस्वस्य अवर्णस्य इत्यस्य तात्पर्यम् अवगतम्? नावगम्यते चेत् पृच्छतु। श्रूयते खलु?
आं महोदय। किमस्ति विपरीतं स्वराणाम्। अत्र अर्थः अवगतः? विपरीतं प्रयत्नं स्वराणां नाम कः अर्थः अस्य? आं महोदय। स्वरवर्णाः। नाम स्वरवर्णानां वा अजवर्णानाम् अभ्यन्तरप्रयत्नः अस्ति विपरीतं सर्वेषाम् अपि। तत्र उच्यते तन्मध्ये केवलं यः ह्रस्वः अवर्णः अस्ति तस्य प्रयोगदशायां तु संवृतं भवति। अवगतं? संवृतम् इति यः अभ्यन्तरप्रयत्नः तद् एकस्य एव वर्णस्य। कस्य वर्णस्य? प्रयोगे ह्रस्वस्य वर्णस्य। अतः प्रयोगे नास्ति चेत् नाम प्रक्रियादशायां नाम यदा प्रक्रिया क्रियते, नाम यत्र राम इति रूपसाधने तत्र यः अकारः दृश्यते मकारे, एवं प्रक्रियादशायां रूपसाधन प्रक्रियादशायां यदि प्रक्रियादशायां नाम किं? व्याकरण प्रक्रियायां, तर्हि व्याकरण प्रक्रियायां सत्याम् अवर्णस्य तु विपरीतमेव अस्ति अन्येषां स्वरवर्णानां यथा। किन्तु प्रयोगदशायाम् अर्थात् यदा अवर्णस्य सिद्धिः जाता तत्र प्रयोगः यदा भवति तस्य संवृतम्। अस्तु, एतावदेव तत्र अवगच्छन्तु यत् स्वरवर्णानाम् अभ्यन्तरप्रयत्नः विपरीतं, ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं भवति, प्रक्रियादशायां तु विपरीतमेव। स्पष्टम्? तर्हि एते सन्ति अभ्यन्तरप्रयत्नाः। स्पृष्टं प्रयत्नं स्पर्शानाम्, ईषत् स्पृष्टम् अन्तस्थानम्, ईषद् विपरीतम् ऊष्मणम्, विपरीतं स्वराणाम्, संवृतं ह्रस्वस्य अवर्णस्य प्रयोगदशायाम्। सर्वेषामपि वाक्यानाम् अर्थः अवगतः सर्वैः? आं महोदय। तर्हि स्पृष्टं प्रयत्न स्पर्शानाम्, अत्र यदुक्तं तर्हि स्पर्शानां नाम स्पर्शसंज्ञकवर्णानां। नाम यद् अस्माभिः दृष्टं यत् अ इ उ क ख ग घ संस्कृते यावन्तः वर्णाः सन्ति तत्र कश्चित् भागः वर्तते। एवं केचित् वर्णाः स्पर्शवर्णाः सन्ति, केचित् वर्णाः अन्तस्थाः वर्णाः सन्ति, केचित् वर्णाः वा ऊष्मवर्णाः सन्ति, केचित् स्वरवर्णाः सन्ति। एवं तत्र पुनः नाम अस्ति। तत् नाम स्वीकृत्य अत्र समासेन संक्षेपेण स्पर्शसंज्ञकवर्णानां स्पृष्टं प्रयत्नम्, अन्तस्थवर्णाः ये सन्ति तेषाम् ईषत् स्पृष्टम्, एवं तत्र संक्षेपेण निर्देशः कृतः। तर्हि अस्माभिः इदं ज्ञातव्यं यत् स्पर्शसंज्ञकवर्णाः के सन्ति, तेन तेषां वर्णानां स्पृष्टम् अभ्यन्तरप्रयत्नः अस्ति इति ज्ञातुं शक्यते खलु? अवगतम्? स्पृष्टं प्रयत्नं स्पर्शानां, तर्हि स्पर्शसंज्ञकवर्णाः के सन्ति इति तु ज्ञातव्यम्। एवमेव ईषत् स्पृष्टम् अन्तस्थानं, तर्हि अन्तस्थवर्णाः के सन्ति, तेषां वर्णानाम् अन्तस्थ इति संज्ञा तद् ज्ञातव्या अस्ति। अतः तदत्र प्रदर्श्यते स्पर्शवर्णाः के। स्पर्शवर्णाः उक्ताः कवर्णतः मवर्णपर्यन्तम्। इदं सर्वं किम् अस्ति? संज्ञाप्रकरणे सर्वं मूलम् इदं विषयः, एते मूलविषयाः। अतः इदं सर्वमपि अवश्यं पठितव्यम्। स्पर्शवर्णाः सन्ति कवर्णतः मवर्णपर्यन्तं। नाम कवर्णतः मवर्णपर्यन्तं नाम इदं माहेश्वरसूत्राणि दृष्ट्वा तस्य क्रमः इति नाच्यते, अत्र नोच्यते। किमस्ति? लौकिकव्यवहारे अस्माभिः लौकिकक्रमः यः पठ्यते, नाम क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म एवं पठ्यते खलु अस्माभिः वर्णमाला। सः क्रमः अत्र स्वीकर्तव्यः। तर्हि तत्र उच्यते कवर्णतः मवर्णपर्यन्तं ये वर्णाः तत्र आगच्छन्ति ते सर्वेपि किं संज्ञकाः?
स्पर्शवर्णाः ते। स्पर्शवान् हा, तर्हि कति वर्णाः तत्र आगच्छन्ति? स्पर्शवर्णाः कवर्णतः म पर्यन्तं नाम पञ्चविंशतिः तत्र पञ्चविंशतिः हा, यतोहि अत्र कश्चित् विशेषः अस्ति। अत्र सर्वे वर्गीयवर्णाः निर्दिष्टाः, अर्थात् कति वर्गाः सन्ति? 5 वर्गाः सन्ति। कु चु टु तु पु। तर्हि पञ्चमेषु वर्गेषु तत्र 25 वर्णाः सन्ति। क क ख ग घ ङ। च नाम च छ ज झ ञ। एवं स्वीकृत्य ककारात् प फ ब भ म इति मकारपर्यन्तं 25 वर्णाः स्पर्शवर्णाः भवन्ति। अवगतम्? तर्हि स्पर्शवर्णाः स्मरणे तिष्ठन्ति खलु? स्पर्शवर्णाः के? कवर्णतः मवर्णपर्यन्तं 25 वर्णाः। तर्हि एतेषां वर्णानाम् अभ्यन्तरप्रयत्नः अस्ति किं? स्पृष्टम्। यतोहि स्पर्शवर्णानां स्पृष्टम् इति अभ्यन्तरप्रयत्नः। पुनः अस्ति अत्र किमासीत्? ईषत् स्पृष्टम् अन्तस्थानम् ईषत् स्पृष्टम् अस्ति। तर्हि अन्तस्थः वर्णः के? तत्र उच्यते 4 वर्णाः अन्तस्थवर्णाः सन्ति। य व र ल एते वर्णाः अन्तस्थवर्णाः सन्ति। अवगतम्? यत् यण् इति प्रत्याहारेण अपि वक्तुं शक्यते। हयवरट् लण् इति माहेश्वरसूत्रमस्ति खलु? हयवरट्, तत्र यकारादारभ्य लण् सूत्र णकारपर्यन्तम् अन्तस्थवर्णाः तत्र क्रमेण निर्दिष्टाः। य व र ल एते 4 य व र ल एते वर्णाः अन्तस्थवर्णाः। पुनः अस्ति ऊष्मवर्णाः। तत्र उक्तं खलु यत् तृतीयं वाक्यं किमस्ति? ईषद्विपरीतम् ऊष्मणाम्। तर्हि ऊष्मवर्णाः के? तत्र उच्यते शलः ऊष्माणः। शल् वर्णाः के भवन्ति? श श स ह नाम 3 सवर्णाः। स तालव्य श, मूर्धन्य श, पुनः दन्त्य स। श श स पुनः ह। पश्यतु तत्र प्रत्याहारे अपि तथा आगच्छति। शल् इति प्रत्याहारे किमस्ति? शल् इति प्रत्याहारः कथं भवति? सशसर् इति सूत्रमस्ति। सशसर् हल्। तर्हि सशसर् इत्यत्र शकारात् अन्तिमं सूत्रं हल् इति लकारपर्यन्तं शल् प्रत्याहारः भवति। अवगम्यते किं वदामि? तर्हि शल् इति प्रत्याहारे स श स ह एते वर्णाः ऊष्मवर्णाः उच्यन्ते। पुनः अस्ति विपरीतं स्वराणाम् उक्तं, नाम स्वरवर्णानां विपरीतं प्रयत्नं। तर्हि स्वरवर्णाः के? तत्र उच्यते स्वरवर्णाः अच्, अचः स्वराः। अर्थात् तत्र माहेश्वरसूत्रे अच् वर्णाः स्वरवर्णाः भवन्ति। अर्थात् कस्मात् सूत्रात् कियत् पर्यन्तं भवति अच् इति प्रत्याहारः? अस्माभिः दृष्टः। अयुण् इति सूत्रात् पर्यन्तम् अयुण् इति सूत्रात् अयुज् इति सूत्रपर्यन्तं केवलं स्वरवर्णाः एव उपदिष्टाः। अ इ उ रील् रि ए ओ ऐ औ एवं। तर्हि अच् वर्णाः सन्ति स्वरवर्णाः। अवगतम्? तर्हि स्वरवर्णानां विपरीतम्। तर्हि अभ्यन्तरप्रयत्नः अवगतः। स्पृष्टं प्रयत्नं स्पर्शानां। स्पर्शवर्णाः सन्ति कवर्णतः मवर्णपर्यन्तम्। ईषत् स्पृष्टम् अन्तस्थानम्। अन्तस्थवर्णाः सन्ति य व र ल 4। तेषामस्ति ईषत् स्पृष्टम्। ईषद्विपरीतम् ऊष्मणाम् नाम स श स ह एते ऊष्मवर्णाः, एतेषाम् ईषद्विपरीतम्। पुनः विपरीतमस्ति स्वरवर्णानाम् अर्थात् अच् वर्णानाम्। पुनः संवृतम् उक्तम्
ह्रस्वस्य वर्णस्य प्रयोगे संवृतं भवति। प्रक्रियादशायां तु विपरीतमेव। तत्र अन्येषामपि वर्णानां विषये उच्यते यत् पूर्वम् आगतं खलु, वर्णानाम् उच्चारणस्थानानि यदा पठितवान् तत्र आगतं खलु अकुह विसर्जनीयानां कण्ठ, तत्र विसर्जनीयः शब्दः आगतः। पुनः उपपद्मानीयानाम् ओष्ठु इत्यत्र उपध्मानीय इति शब्दः आगतः। पुनः जिह्वामूलीयस्य जिह्वामूलम् इत्यत्र जिह्वामूलीयः इति शब्दः पठितः। पुनः नासिक अनुस्वारस्य अत्र अनुस्वारः इति वर्णः शब्दः पठितः। एते वर्णाः किं सन्ति अत्र? तत्र वर्णमालायां तु नाम माहेश्वरसूत्राणि 14 माहेश्वरसूत्राणि यानि सन्ति तत्र तु नास्ति खलु। तत्र तु अ इ क ख ह एते वर्णाः एव सन्ति। विसर्जनीयः उपध्मानीयः एते वर्णाः तत्र न उपदिष्टाः। अतः एतेषां वर्णानां विषये वदति, अत्र परिचयं ददाति। जिह्वामूलीयः, जिह्वामूलीयः कः? तत्र पश्यतु क ख इति कखाभ्यां पूर्वम् अर्धविसर्गसदृशः इति लिखितं, पुस्तके लिखितं, पश्यतु। इदं सर्वं जिह्वामूलीयः कुत्र भवति? सन्धिप्रकरणे भवति। तत्र सन्धिप्रकरणे उदाहरण यदा आगच्छति उदाहरणं तदा वयं पश्यामः। अस्तु, जिह्वामूलीयः नाम कः? तत्र उच्यते क ख इति वर्णयोः पूर्वम् अर्धविसर्गसदृशः किञ्चित् चिह्नं यद् दृश्यते, अर्धविसर्गसदृश, न तु सम्पूर्ण विसर्ग, अर्धविसर्ग इति चिह्नं दृश्यते खलु ककारात् पूर्वं, द्रष्टुं शक्यते खलु। इदं यत् चिह्नं प्रयुज्यते, इदं चिह्नं किमस्ति? लेखनसमये प्रायः बहुभिः न प्रयुज्यते, परन्तु सन्धि क्रियते चेत् तत्र प्रयोगः तस्य भवति। कथं भवति सन्धौ, तत् सन्धिप्रकरणे वयं पश्यामः। परन्तु इदं किञ्चित् चिह्नम् अस्ति संस्कृतवर्णमालायां यदुच्यते जिह्वामूलीयः। अर्धविसर्गसदृशः। तर्हि कुत्र अर्धविसर्गसदृशः? ककारात् पुनः खकारात्, एतौ द्वौ वर्णौ एव, एतयोः द्वयोः वर्णयोः पूर्वम् एव जिह्वामूलीयः चिह्नं द्रष्टुं शक्यते, अन्यत्र न भवति। नाम पकारे अथवा तत्र हकारे इत्यादौ पूर्वं जिह्वामूलीयः न भवति, केवलं खकारात् पूर्वं ककारात् पूर्वम् इति वर्णद्वयोः पूर्वमेव अर्धविसर्गसदृशः किञ्चित् चिह्नं भवति, यत् जिह्वामूलीयः इत्युच्यते। अवगतम्? अन्यः अस्ति उपध्मानीयः। उपध्मानीयः अयमपि तथैव अस्ति, केवलं पकारात् फकारात् च पूर्वं प्रयुज्यते अयं वर्णः। तस्य चिह्नं समानमेव, अर्धविसर्गसदृशः। तर्हि जिह्वामूलीयः कः, उपध्मानीयः कः इति कथं द्रष्टुं शक्यते, ज्ञातुं शक्यते? पकारात् खकारात् पूर्वम् अस्ति चेत् सः जिह्वामूलीयः। यदि पकारात् फकारात् वा पूर्वम् अस्ति तत् चिह्नं, तर्हि तत् उपध्मानीयः अस्ति। अवगतम्? अतः ककार खकारयोः अथवा ककार खकाराभ्यां पूर्वम् अर्धविसर्गसदृशः वर्णः जिह्वामूलीयः भवति। पकार फकाराभ्यां पूर्वम् अर्धविसर्गसदृशः वर्णः उपध्मानीयः भवति। सर्वैः अवगतं खलु? कुत्र अस्य प्रयोगः भवति इति तत्र यदा उदाहरणम् आगच्छति सन्धिप्रकरणे तदा स्पष्टं भविष्यति। अस्तु, तथा अस्ति अनुस्वारः। अनुस्वारवर्णस्तु न पठितः खलु, नाम तत्र तु माहेश्वरसूत्रे 14 माहेश्वरसूत्रे अनुस्वारवर्णः नागतः। तर्हि अनुस्वारः नाम कः? तत्र उच्यते अम् इति अनुस्वारः, नाम तत्र अनुस्वारस्य प्रयोगः तत्र प्रदर्शितः। अम् इत्यत्र किम् अस्ति? अकारात् उपरि एकं चिह्नम् आगतम्,
यस्य उच्चारणम् अम् इत्येवं प्रकारेण भवति तद् भवति अनुस्वारवर्णः। नाम यथा पुस्तकं पठति अथवा ग्रामं गच्छति एवं किं भवति यत् अनुस्वारस्य तत्र प्रयोगः भवति। विसर्गः, विसर्गस्य तत्र उदाहरणं दर्शितम्। उदाहरणम् अह नाम अकारात् परं यः चिह्नः अस्ति सः भवति विसर्गः चिह्नः। स एव विसर्जनीयः, विसर्ग नाम विसर्जनीयः इति अस्ति वर्णानां परिचयः। स्पर्शवर्णाः, अन्तस्थवर्णाः, ऊष्मवर्णाः, स्वरवर्णाः, पुनः जिह्वामूलीयः, उपध्मानीयः, अनुस्वारः, विसर्गः। अवगतम्? आम्। अस्तु, तर्हि अत्र प्रयत्नः अस्माभिः दृष्टः यत् आभ्यन्तरप्रयत्नः बाह्यप्रयत्नः इति द्विविधः प्रयत्नः अस्ति। तत्र आभ्यन्तरप्रयत्नः अस्माभिः पठितः यत् स्पृष्टम्, ईषत् स्पृष्टम् इत्येवं पञ्चविधः अभ्यन्तरप्रयत्नः अस्ति। केषां वर्णानां किम् अभ्यन्तरप्रयत्नः इत्यपि दृष्टम्। स्पर्शवर्णानां स्पृष्टम्, अन्तःस्थानाम् ईषत् स्पृष्टम् इत्येवम् अस्ति। इदं कण्ठस्थीकरणं कर्तव्यम् अस्ति। अवगतम्? एवं प्रकारेण अस्ति आभ्यन्तरप्रयत्नः। बाह्यप्रयत्नः अस्माभिः दृष्टः यद् एकादशविधः अस्ति। विवारः, संवारः, श्वासः, नादः। तर्हि एते बाह्यप्रयत्नाः केषां वर्णानां भवति तदत्र लिखितमस्ति। बाह्यप्रयत्नः केषां वर्णानां कः बाह्यप्रयत्नः भवति। तत्र बाह्यप्रयत्नः एकादशविधः अस्ति खलु, एकादश बाह्यप्रयत्नः। तत्र कश्चित् गणं स्वीकृत्य तत्र बाह्यप्रयत्नाः भवन्ति वर्णानां। नाम विवारः, श्वासः, अघोषः इति त्रयाणां समुदायः अथवा गणः केषाञ्चित् वर्णानां बाह्यप्रयत्नः भवति। एवं संवारः, नादः, घोषः इति एकः समुदायः अथवा गणः केषाञ्चित् वर्णानां भवति। एवं प्रकारेण तत्र बाह्यप्रयत्नाः भवन्ति वर्णानां। यथा खर्, खरः, विवारः, श्वासः, अघोषः। नाम खर् वर्णानां बाह्यप्रयत्नाः विवारः, श्वासः, अघोषः इति सन्ति। अवगतम्? अर्थात् त्रयाणां समुदायः बाह्यप्रयत्नाः भवन्ति वर्णानां। प्रथमं भवति उच्यते विवारः, श्वासः, अघोषः इति केषां भवति तत्र उच्यते खर वर्णानां। खर्, खर् इति प्रत्याहारः अस्ति। कुत्र भवति खर् प्रत्याहारः? पश्यतु, प्रत्याहारस्य प्रयोगः वारं वारम् आगमिष्यति सन्धिप्रकरणे। अतः किं कर्तव्यं? माहेश्वरसूत्राणि कण्ठस्थी कर्तव्यानि। नाम सूत्रमस्ति किं? खफ छठ थ चट तब् सूत्रमस्ति। ततः सशसर् इति सूत्रे रेफ इति संज्ञक तत् स्वीकृत्य खर् इति प्रत्याहारः भवति। माहेश्वरसूत्राणि पश्यतु किमस्ति अत्र। पश्यतु, खफ छठ थ चट तब् ततः सशसर् इति रेफ पर्यन्तं। तर्हि के वर्णाः आगच्छन्ति एकवारं पठतु। के वर्णाः तत्र आगच्छन्ति? दृष्ट्वा पठतु, के वर्णाः तत्र आगच्छन्ति? ख फ छ ठ थ च ट त क प श ष स। एवं ख फ छ ठ थ च ट त क प स श स। अवगतम्? एते खर् वर्णाः सन्ति। अतः किं उच्यते तत्र बाह्यप्रयत्ने? खर् वर्णाः विवारः, श्वासः, अघोषः। अर्थात् खर् वर्णानां बाह्यप्रयत्नः
विवारः श्वासः अघोषश्च। अवगतम्? एवं हस् वर्णानाम् अस्ति संवारः नादः घोषश्च। अर्थात हस् वर्ण नाम हस् प्रत्याहारे ये वर्णाः सन्ति। हस् प्रत्याहार कुत्र भवति? पश्यतु, हस् प्रत्याहारः दृष्ट्वा वदतु कुत्र भवति हस् प्रत्याहारः, कस्मात् वर्णात् कियत्? सूत्रे हकारात् जबगडदश सूत्रे शकार पर्यन्तं शकार इति हस् प्रत्याहारः। तर्हि के वर्णाः भवन्ति तत्र? हयवर न्यमगणन झभ घढध जबगडद। एते वर्णाः हस् वर्णाः सन्ति। तर्हि हस् वर्णानां विषये उच्यते हस् वर्णानां बाह्यप्रयत्नाः संवारः नादः घोषश्च। अवगतम्? तर्हि खरवर्णानां बाह्यप्रयत्नाः विवारः श्वासः अघोषाश्च। हस् वर्णानां संवारः नादः घोषाश्च। पुनः अस्ति अल्पप्राणः महप्राणः अपि अस्ति बाह्यप्रयत्ने अस्ति खलु। अत्र पश्यतु, विवारः संवारः श्वास नाद घोष अघोष इति तु षट् जातः। ततः अस्ति अल्पप्राणः महप्राणः। अल्पप्राणः महप्राणः केषां भवति तद्विषये उच्यते। अल्पप्राणः वर्ग प्रथम तृतीय पंचम वर्णाः भवन्ति अल्पप्राणः। पुनः यण् अंतस्थ वर्णाः, अर्थात प्रथम तृतीय पंचम वर्णाः पुनः अंतस्थ वर्णाः भवन्ति अल्पप्राणाः। अवगतम्? वर्गे प्रथम तृतीय पंचम। तर्हि प्रथम तृतीय पंचम वर्णाः के आगच्छन्ति? कवर्गं पश्यामश्चेत् कवर्गे प्रथम तृतीय पंचम वर्णः कः भवति? कवर्गे क ग ङ। क ग पुनः पंचम वर्ण ङ। एवं सर्वे प्रत्येकं वर्गेषु प्रथम तृतीय पंचम वर्णाः अल्पप्राणाः भवन्ति। पुनः यण् नाम अंतस्थ वर्णः। यण् नाम यवरल एतेषां वर्णानाम् अल्पप्राणः भवति। तर्हि महप्राणः केषां भवति? तत्र उच्यते वर्गीय द्वितीय पुनः चतुर्थ। यतोहि पंचम प्रथम तृतीय पंचम एतेषाम् अल्पप्राणः। तर्हि द्वितीय पुनः चतुर्थो, द्वितीय चतुर्थो वर्णो महप्राणो। वर्गीय द्वितीय पुनः चतुर्थ वर्णाः। अवगतम्? पुनः अस्ति शल्। शल् नाम उष्मवर्णः खलु। शल् स श सः। एवं वर्गीय द्वितीय वर्णाः चतुर्थ वर्णाः पुनः स श सः एते वर्णाः महप्राणवर्णाः सन्ति इति बाह्यप्रयत्नाः वर्णानाम्। कः न अवगतः? अवगतः खलु? अस्ति राई गाङ्गुली। राई महोदय श्रूयते? आं महोदय, अवगतम्। बाह्यप्रयत्नाः कतिविधः? 11। 11 विधाः। तर्हि अत्र दृष्ट्वा वदतु। तर्हि केषां वर्णानां बाह्यप्रयत्नाः किं लिखितमस्ति पश्यतु, पठतु एकवारम्। विवारः श्वासः अघोषः। खर् प्रत्याहारः वर्णः। एवं वदतु, खर् वर्णानां बाह्यप्रयत्नाः सन्ति विवारः श्वासः अघोषश्च। एवं खलु? खर् प्रत्याहाराणां न, खर् प्रत्याहाराणां नास्ति। खर् एकः प्रत्याहारः, तस्मिन् प्रत्याहारे वर्णाः सन्ति। खर् प्रत्याहारे खफ वर्णानां
कप कप शशस वर्णाः सन्ति। अस्तु, पठतु। ततः किमस्ति? संवारः नादः घोषः। हश् प्रत्याहारे हयवर ल ञ म गणन झभ घढ ध जब गडद वर्णाः सन्ति। हश् प्रत्याहारे के वर्णाः सन्ति इति तु भिन्नः विषयः। अत्र वक्तव्यं हश् वर्णानां बाह्यप्रयत्नाः के सन्ति इति वदतु। हश् वर्णानां बाह्यप्रयत्नाः के सन्ति? हश् प्रत्याहारे बाह्य प्रयत्नं के सन्ति? हश् प्रत्याहारे तत्र अस्ति खलु संवारः नादः घोषः इति अस्ति खलु लिखितम्। अवगम्यते दृष्ट्वा? आं महोदय, अवगतम्। एवं तत्र कण्ठस्थीकरणार्थम् एवं पठितव्यं खलु। खरः खर् वर्णानां विवारः श्वासः अघोषः। हश् वर्णानां संवारः नादः घोषः। अधुना खर् प्रत्याहारे के वर्णाः सन्ति, हश् प्रत्याहारे के वर्णाः सन्ति इति तु माहेश्वरसूत्राणि तत्र कण्ठस्थीकरणं कर्तव्यं। तद्वारा एव तत्र के वर्णाः सन्ति इति द्रष्टव्यं खलु। तर्हि खर् वर्णानां विवारः श्वासः अघोषः, हश् वर्णानां भवति संवारः नादः घोषः। एवम्। अस्तु, अल्पप्राणः बाह्यप्रयत्नः केषां वर्णानां भवति? अल्पप्राणः प्रथम तृतीय पञ्चम वर्णाः। पुनः कवर्गे क ग ग नास्ति, तत् नापेक्षते। पञ्चम प्रथम तृतीय पञ्चम इत्युच्यते चेदेव अलम्। अन्यः कः अस्ति? यण् यण् यण्। प्र यण् नाम यण् वर्णाः। यण् वर्णाः नाम यण् प्रत्याहारस्थ वर्णाः। अवगतम्? यण् प्रत्याहारस्थ वर्णाः नाम य व र ल। तर्हि वर्गीय प्रथम तृतीय पञ्चम वर्णाः पुनः यण् वर्णाः अल्पप्राणाः सन्ति। अवगतम्? आं महोदय। महाप्राणवर्णाः? महाप्राणः वर्णः वर्गे द्वितीय चतुर्थौ शल् प्रत्याहारस्थ वर्णाः महाप्राणः। द्वितीय चतुर्थौ वर्णौ पुनः शल् प्रत्याहारस्थ वर्णाश्च महाप्राणवर्णाः सन्ति। अवगतम्? अवगतम्। अस्तु, कस्यचित् प्रश्नः अस्ति वा अत्र बाह्यप्रयत्नविषये अथवा आभ्यन्तरप्रयत्नविषये, बाह्यप्रयत्नविषये वा कस्यचित् प्रश्नः अस्ति अत्र? प्रियन्त चक्रवर्ती, प्रियन्त महोदय श्रूयते? आम्। अवगम्यते? पाठः अवगम्यते? आम् महोदय। हश् वर्णानां बाह्यप्रयत्नाः के वदन्तु? हश् वर्णानां बाह्यप्रयत्नाः? संवारः नादः घोषश्च। एवम्। अस्तु, नावगम्यते चेत् पृच्छतु अवश्यम्। तर्हि प्रथमतः एकवारं पश्यामः किं किम् अस्माभिः अद्य पठितं। वर्णानाम् उच्चारणस्थानानि अस्माभिः दृष्टानि। वर्णानाम् उच्चारणस्थानानि, केषां वर्णानां किम् उच्चारणस्थानं भवति। अग्रिमवर्गे अवश्यम् इदं सर्वम् उच्चारणस्थानानि पुनः अभ्यन्तरप्रयत्नः, विशेषतः अभ्यन्तरप्रयत्नः अवश्यं कण्ठस्थीकरणं कर्तव्यम्। इदं भवन्तः एवं भवतां स्वपुस्तिकायाम् एकमेकं पठित्वा लिखितुं शक्यते। अस्तु, लिखित्वा तत्र होम्वर्क् मध्ये अपि प्रेषितुं शक्यते। तर्हि किमस्ति? अकुह विसर्जनीयानां कण्ठः, ईचु यशानां तालु, रीटु रसानां मूर्धा, ऋतु लसानां दन्तः। एवं प्रकारेण तत्र क्रमेण एव तत्र
कण्ठस्थीकरणं कर्तव्यं, तेन स्मरणे तिष्ठति। अस्तु, तर्हि अत्र अस्ति वर्णानाम् उच्चारणस्थानानि सन्ति, ततः प्रयत्नः, वर्णानाम् उच्चारणे कश्चित् प्रयत्नः भवति, सद्विविधः भवति। आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नश्च। आभ्यन्तरप्रयत्नः पुनः 5धा, बाह्यप्रयत्नः 11धा। तत्र आभ्यन्तरप्रयत्नः 5धा किं किं? स्पृष्ट, ईषत् स्पृष्ट, ईषद् विवृत, विवृत संवृतञ्च इति 5धा अभ्यन्तरप्रयत्नः। स्पृष्टं प्रयत्नः स्पर्शानां, नाम केषां वर्णानां स्पृष्टं प्रयत्नं, केषां वा ईषत् स्पृष्टम् इति तत्र पुनः पृथक् पृथक् दर्शयति। स्पृष्टं प्रयत्नः स्पर्शानां, ईषत् स्पृष्टम् अन्तस्थानां, ईषद् विवृतम् ऊष्मणां, विवृतं स्वराणां, ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं, प्रक्रियादशायां तु विवृतम्। पुनः तत्र पुनः उक्तं यत् तर्हि स्पर्शवर्णाः के, अन्तस्थवर्णाः के सन्ति, ऊष्मवर्णाः वा के सन्ति इति तत्र वर्णानां परिचयः पुनः तत्र दर्श्यते। के स्पर्शवर्णाः सन्ति अवर्णतः मवर्णपर्यन्तम्, एवं ऊष्मवर्णाः के सन्ति अवगतं? नाम स श सः एतेषां वर्णानाम् ऊष्मवर्णाः इति संज्ञा। एवं य व र ल यड् वर्णाः ये सन्ति तेषाम् अन्तस्थ इति संज्ञा अस्ति। ततः बाह्यप्रयत्नाः आगताः, 11विध बाह्यप्रयत्नाः सन्ति। तत्र केषां वर्णानां किं किं बाह्यप्रयत्नः भवति तदत्र प्रदर्श्यते। अवगतम्? अस्तु, इदं तु सर्वम् अवश्यं भवद्भिः पठितव्यमस्ति, तेन सह कण्ठस्थीकरणमपि कर्तव्यम्। यतोहि एते एव प्रधानमुख्याः विषयाः सन्ति। ततः तत्र संज्ञाप्रकरणे एकम् अन्यत् सूत्रम् अवश्यं पठितव्यमस्ति। तत् किञ्चित् पठ्यते अस्माभिः। इतः परं सन्धिप्रकरणम् आरभ्यते अग्रिमवर्गात्। इदं यत् सूत्रमस्ति, तुल्यस्य प्रयत्नं सवर्णम्। किमस्ति? तुल्यस्य प्रयत्नं सवर्णम्। इदं सिद्धान्तकौमुद्याम् अथवा लघुसिद्धान्तकौमुद्यां संज्ञाप्रकरणे द्रष्टुं शक्यते सूत्रमस्ति इदं। तुल्यस्य प्रयत्नं सवर्णम्। इदम् अस्ति संज्ञासूत्रमस्ति। अस्तु, भवन्तः इदं जानन्ति वा यत् कतिविधं सूत्रं वर्तते पाणिनीयव्याकरणे? पाणिनीयव्याकरणे 6विध। षड्विधसूत्राणि सन्ति। किं किं? संज्ञा, परिभाषा, विधि, नियम, अतिदेश, अधिकार। संज्ञा च परिभाषा च किमस्ति? संज्ञा च परिभाषा च संज्ञा च परिभाषा च अतिदेश अधिकारश्च इति षड्विधं सूत्रलक्षणम्। अवगतम्? संज्ञा अस्ति, नाम पाणिनीयव्याकरणे सूत्राणि यानि सन्ति तेषां 6 प्रकाराः सन्ति। नाम षड्विधं सूत्रं सन्ति, षड्विधं सूत्राणि। किं किं? कतिपयानि सूत्राणि तत्र सन्ति अष्टाध्याय्यां संज्ञासूत्राणि, कतिपयानि तत्र विधिसूत्राणि, कतिपयानि तत्र परिभाषासूत्राणि। एवं प्रकारेण किं किम् अस्ति? संज्ञा, परिभाषा, विधि, अतिदेश, अधिकार, पुनः नियमसूत्र। एवं षड्विधसूत्राणि पाणिनीयव्याकरणे सन्ति। एवं तत्र एकं तत्र भवति तुल्यस्य प्रयत्नं सवर्णम् इति संज्ञासूत्रमस्ति। अर्थात् संज्ञासूत्रस्य नाम तेन सूत्रेण काचित् संज्ञा विधीयते, अतः तस्य संज्ञासूत्रम् इति नाम भवति। अवगतम्? अस्तु, तर्हि अनेन सूत्रेण का संज्ञा विधीयते? सवर्ण इति संज्ञा विधीयते। तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रे सवर्णम् इति यत् पदं दृश्यते तदेव अत्र संज्ञापदम्।
नाम सवर्णम् इति संज्ञा अनेन सूत्रेण विधीयते, अतः संज्ञासूत्रम्। अस्तु, तर्हि सूत्रार्थं वयं पश्यामः। अस्मिन् सूत्रे कति पदानि तत्र सन्ति? तुल्यस्य प्रयत्नं सवर्णम् इति पदद्वयम् अत्र वर्तते। तुल्यस्य प्रयत्नम् एकं पदं, सवर्णम् इति अपरं पदम्। तुल्यस्य प्रयत्नम् इति पदं प्रथमा विभक्तौ एकवचने अस्ति रूपम्। सवर्णम् इति अपि पदं प्रथमा विभक्तेः एकवचनान्तं रूपम्। अत्र सूत्रार्थ अवगमनार्थं तत्र पदस्य अर्थः पूर्वम् अवगन्तव्यमस्ति। तुल्यस्य प्रयत्नम् इति शब्दस्य पदस्य वाकः अर्थः। अत्र तुल्यस्य प्रयत्नम् इति शब्दे पुनः पदे, एकस्मिन् पदे तत्र के शब्दाः सन्ति? तुल्यम्, आस्यं, प्रयत्नः इति शब्दाः सन्ति। तत्र आस्यञ्च प्रयत्नश्च इति अस्य प्रयत्नौ इति अत्र समासः अस्ति। किमस्ति? अस्य प्रयत्नम् इति दृश्यते खलु, तत्र समासः अस्ति आस्यञ्च प्रयत्नश्च इति अस्य प्रयत्नौ। अत्र कः समासः भवति? यत्र एवं चकारप्रयोगेण समासः क्रियते इतरतरयोगद्वन्द्वः। इतरेतरद्वन्द्वः। आस्यञ्च प्रयत्नश्च इति अस्य प्रयत्नौ। ततः पुनः अस्य प्रयत्नौ इति पदेन सह तुल्यम् इति पदस्य समासः भवति। पुनः प्रथमं समासः जातः आस्यञ्च प्रयत्नश्च अस्य प्रयत्नौ, पुनः तुल्यौ अस्य प्रयत्नौ यस्य इति विग्रहे पुनः समासः भवति। तुल्यौ अस्य प्रयत्नौ यस्य, यस्य नाम यस्य वर्णजालस्य, तत् तुल्यस्य प्रयत्नम् इति समस्तं पदम्। सूत्रे किमस्ति? तुल्यस्य प्रयत्नं। तत्पदं कथं सिद्ध्यति? तत् दर्शयति पृथक् कृत्वा। आस्यञ्च प्रयत्नश्च इति अस्य प्रयत्नौ पूर्वं समासः जातः। ततः तुल्यौ अस्य प्रयत्नौ यस्य वर्णजालस्य, तत् तुल्यस्य प्रयत्नम् इति बहुब्रीहि समासः पुनः। एवं प्रकारेण तुल्यस्य प्रयत्नम् इति शब्दः। तर्हि तुल्यस्य प्रयत्नं सवर्णं नाम सवर्णसंज्ञकं भवति। तर्हि सम्पूर्णः सूत्रार्थः कः भवति? अत्र पश्यतु। तुल्यौ अस्य प्रयत्नौ यस्य वर्णजालस्य, अत्रैव सूत्रार्थः अस्ति। तुल्यौ अस्य प्रयत्नौ, तुल्यौ नाम तुल्यं शब्दस्य कः अर्थः? समानम्। समानं। तुल्यं नाम समानं, सदृशं वा। तर्हि किमत्र तुल्यं भवति? उच्यते अस्य प्रयत्नौ, नाम अस्य प्रयत्नौ तुल्यौ समानौ वा। अस्यं प्रयत्नश्च यत्र तुल्यं भवति। अस्यम् इति शब्दस्य तर्हि कः अर्थः? अस्यं शब्दस्य अर्थः भवति यदस्माभिः पठितं वर्णानाम् उच्चारणस्थानं, तदेव अस्यम् इत्युच्यते। अस्यं नाम तालवादिस्थानम्, अर्थात् तालु आदि उच्चारणस्थानं वर्णानाम्। अवगतम्? अस्यं शब्दस्य सामान्य अर्थः भवति मुखम्। अस्यं नाम मुखम्। तत्र अत्र सूत्रे अस्यं शब्दस्य केवलं मुखम् इति अर्थः न, अपितु मुखे यद् उच्चारणस्थानं वर्तते, यानि उच्चारणस्थानानि, तत्सर्वम् अस्यम् उच्यते। अतः सूत्रार्थे तत् अतः उच्यते ताल्वादिस्थानं, नाम अस्यं शब्दस्य अर्थः अस्ति तालु प्रभृति उच्चारणस्थानं। तर्हि कस्य उच्चारणस्थानं? तालु प्रभृति। तालु प्रभृति कस्य उच्चारणस्थानं भवति? वर्णस्यैव खलु, अकारादि वर्णस्यैव। तर्हि वर्णानाम् उच्चारणस्थानं, पुनः प्रयत्नः। प्रयत्नः नाम अस्माभिः यत् पठितम् अभ्यन्तरप्रयत्नः।
प्रयत्नः यद्यपि द्विविधः अस्ति, किं किं प्रयत्नः द्विविधः, अभ्यन्तरप्रयत्नः बाह्यप्रयत्नश्च। हा, तथापि अस्मिन् सूत्रे प्रयत्नशब्देन आभ्यन्तरप्रयत्नस्यैव ग्रहणं भवति। अस्तु, अतः अस्यं नाम वर्णानाम् उच्चारणस्थानं, प्रयत्नः शब्दस्य आभ्यन्तरप्रयत्नः। तर्हि उच्चारणस्थानं, वर्णानाम् उच्चारणस्थानं पुनः आभ्यन्तरप्रयत्नश्च इति एतौ द्वौ यत्र तुल्यौ वा समानौ भवति, यत्र नाम यस्य वर्णस्य येन वर्णेन सह तुल्यं भवति, तौ द्वौ वर्णौ परस्परं सवर्णसंज्ञौ भवतः। पश्यतु पुनः तत्र सूत्रार्थः लिखितः सारल्येन, ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इत्येतद्द्वयं यस्य वर्णस्य येन वर्णेन सह तुल्यं भवति, तौ वर्णौ परस्परं सवर्णसंज्ञौ भवतः। तस्य अर्थः ताल्वादिस्थानं नाम वर्णानां ताल्वादिस्थानम् अर्थात् उच्चारणस्थानं, तत् तालु कंठ कंठोष्ठं वा यद्वा भवतु, वर्णानां तालु आदि उच्चारणस्थानं यद् वर्तते, पुनः यद् आभ्यन्तरप्रयत्नः वर्तते इति द्वयमपि यस्य वर्णस्य येन वर्णेन सह तुल्यं भवति। एकं भवति चेत् न भवति, उच्चारणस्थानमपि समानं भवेत्, पुनः आभ्यन्तरप्रयत्नः अपि समानं भवेत्। तथा यस्य वर्णस्य ताल्वादि उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च यस्य वर्णेन सह तुल्यं समानं भवति, तौ वर्णौ अथवा ते वर्णाः परस्परं सवर्णसंज्ञकाः भवन्ति। सूत्रार्थः अवगतः? आं महोदय। किम् अवगतम्? एकवारं वदतु, किम् अवगतम्? ताल्वादि उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च यस्य येन वर्णेन सह समानं भवति, तौ वर्णौ परस्परं सवर्णसंज्ञौ भवतः। अर्थात् अत्र संज्ञा भवति सवर्ण संज्ञा। सवर्ण इति शब्देनैव ज्ञायते खलु, समानः वर्णः इति सवर्णम्। अर्थात् एकस्य वर्णस्य समानवर्णः कश्चिदस्ति, तर्हि यथा लोके अपि उच्यते खलु, अयं जनः तस्य तेन जनेन वा पुरुषेण सह समानः अस्ति, नाम तत्सदृशः जनः अयं। तर्हि तत् कदा उच्यते? तस्य जनस्य तत्र वर्णं दृष्ट्वा अथवा तस्य व्यवहारं दृष्ट्वा इत्यादि दृष्ट्वा तत्र उच्यते खलु, अस्य जनस्य समानः सदृशः जनः अयम्। एवं वर्णानां विषये अपि अस्ति, कस्य वर्णस्य सदृशवर्णः कः अस्ति, तत् कथं निर्णीयते? तत् एवं गुणद्वयं दृश्यते तत्र। किं किम्? उच्चारणस्थानं समानं भवेत्, पुनः आभ्यन्तरप्रयत्नः समानं भवेत्। तर्हि एतद्द्वयं कश्चित् किञ्चित् एकं भवति चेत् तत्र सवर्णं वक्तुं न शक्यते। द्वयमपि यत्र द्वयोः वर्णयोः अथवा वर्णानाम् उच्चारणस्थानम् आभ्यन्तरप्रयत्नः यदि समानं भवेत्, तर्हि ते वर्णाः परस्परं सवर्णवर्णाः सन्ति। अवगतम्? यथा उदाहरणम् एकं वदामि। क वर्गे ये वर्णाः सन्ति, क वर्गे कु नाम क वर्गे, तर्हि क ख ग घ ङ, तत्र पश्यतु ककारस्य उच्चारणस्थानं किमस्ति? कण्ठः। पश्यतु, एतं सूत्रार्थम् अवगन्तुमेव इतः पूर्वम् उच्चारणस्थानानि आभ्यन्तरप्रयत्नश्च प्रदर्शितः, अन्यथा सूत्रार्थः स्पष्टः नावगम्यते। तर्हि कवर्णस्य उच्चारणस्थानं किं दृष्टं? कण्ठः, अकुह विसर्जनीयानां कण्ठः। उच्चारणस्थानं कण्ठः अस्ति, अस्तु, तर्हि आभ्यन्तरप्रयत्नः कः अस्ति? तदपि द्रष्टव्यम्। पृष्ठः अस्ति। स्पृष्टं प्रयत्नं स्पर्शानम्,
स्पर्श मध्ये ककार आगच्छति, तर्हि ककारस्य उच्चारणस्थानमस्ति कण्ठः, आभ्यन्तरप्रयत्नः अस्ति स्पृष्टम्। एवं कण्ठः पुनः आभ्यन्तरप्रयत्नः स्पृष्टम् इति कवर्गे अन्ये ये वर्णाः सन्ति तेषां सर्वेषामपि सन्ति न वा? पश्यतु, ककारस्य अपि उच्चारणस्थानं कण्ठः, यतोहि अकुह विसर्जनीयानां कण्ठः इत्यत्र कु इत्यनेनैव तत्र निर्देशः कृतः। तेन तद्वर्गे ये वर्णाः सर्वेषामपि उच्चारणस्थानं किं भवति? कण्ठः एव। तर्हि ककारेण सह खकार, गकार, घकार वा नकार वा सर्वेषामपि उच्चारणस्थानं समानमस्ति, अस्ति न वा? अस्ति न वा? तत्र एवं लेखनेन अथवा कथनेन न सिद्ध्यति खलु, तत्र विचारः कर्तव्यः, भवति न वा? कथं भवति तर्हि? भवति चेत् तर्हि अकुह विसर्जनीयानां कण्ठः इति वचनेन कवर्गे ये वर्णाः सर्वेषामपि उच्चारणस्थानं कण्ठः अस्ति। अस्तु, आभ्यन्तरप्रयत्नः तत्र उक्तः स्पृष्टं प्रयत्नं स्पर्शानाम्, अर्थात् स्पर्शवर्णानां सर्वेषामपि स्पृष्टं भवति। तर्हि कवर्गे ये वर्णाः सन्ति ते सर्वे अपि स्पृष्टवर्णाः, स्पर्शसंज्ञकाः, अतः आभ्यन्तरप्रयत्नः अपि सर्वेषां समानमेव। एवं कृत्वा क, ख, ग, घ, ङ नाम कवर्गे ये वर्णाः सन्ति सर्वेषामपि उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च समानं भवति। अतः किं भवति? ते वर्णाः परस्परं तेन किं भवति? सवर्णसंज्ञकाः भवन्ति। तस्य अर्थः ककारस्य सवर्णः खकारः, पुनः खकारस्य सवर्णः ककारः। परस्परम् इति शब्दस्य कः अर्थः? ककारस्य सवर्णः खकारः यथा, तथैव खकारस्य अपि सवर्णः ककारः इति परस्परम्। एवं प्रकारेण तद्वर्गे सर्वेषामपि वर्णानां परस्परं सवर्णसंज्ञा भवन्ति। अवगतं वा सूत्रार्थः? अवगतः? आं महोदय। एवं तत्र कवर्गे यथा भवन्ति तद्वत् चु, टु, तु, तु, एवं पवर्गे, चवर्गे, ते अपि वर्गे नाम एकस्मिन् वर्गे सर्वे अपि वर्णाः परस्परं सवर्णसंज्ञकाः भवन्ति, यतोहि तेषाम् उच्चारणस्थानम् अभ्यन्तरप्रयत्नः वा उभयमपि समानमस्ति। अवगतम्? महोदय, नकारस्य उच्चारणस्थानं कण्ठः, नासिका च, तदपि किं ककारस्य सवर्णम् अस्ति इति प्रश्नस्तु भवता पृष्टं। तत्र अत्र विषयः कश्चित् विशेषः अस्ति, तथापि भवता पृष्टं चेत् अहं वदामि। अस्तु, भवती कं वर्णं पृष्टवान्? ककारेण सह नकारः। अस्तु, महोदयायाः प्रश्नः अस्ति यत् उच्चारणस्थानम् अभ्यन्तरप्रयत्नः समानं भवति चेत् सवर्णः भवति इति उक्तम् मया। तस्याः प्रश्नः अस्ति ककारेण सह ङकारस्य सवर्णं भवति न वा? यतोहि ककारस्य ङकारस्य च उच्चारणस्थानं तु समानमस्ति। किमस्ति? कण्ठः। आभ्यन्तरप्रयत्नः अपि समानमस्ति। किमस्ति? आभ्यन्तरप्रयत्नः स्पृष्टं। किन्तु एकत्र पुनः उच्चारणस्थानविषये एकत्र उक्तं पुनः किं? ञमगणनानां नासिका च। अवगतम्? तत्र किम् उक्तं? पुनः ञमगणन एतेषां वर्णानां नासिका अपि उच्चारणस्थानं भवति। तर्हि ककारस्य तु उच्चारणस्थानं नासिका नास्ति, केवलं ङकारस्य अस्ति। अधुना ककारस्य उच्चारणस्थानं केवलं कण्ठः, किन्तु ङकारस्य उच्चारणस्थानं कण्ठेन सह नासिका अपि अस्ति। तर्हि उच्चारणस्थानं समानं न भवति खलु।
ककारस्य गकारस्य च नासिकास्थानम् अधिकं भवति खलु गकारस्य। अवगतं प्रश्नः? यद्यपि कण्ठेन सह तु मेलनं भवति, किन्तु नासिकास्थानम् अधिकमस्ति गकारस्य, तर्हि सवर्णसंज्ञा भवति वा तयोः इति प्रश्नः। प्रश्नः अवगतः खलु अन्ये? आम् महोदय। यतोहि गकारस्य नासिकास्थानम् अधिकमस्ति, यत् ककारस्य नास्ति, तर्हि ककारेण सह गकारस्य सवर्णम् अस्ति इति कथं वक्तुं शक्यते? परन्तु भवति। कथं भवति तर्हि? तत्र समाधानमस्ति यत् अत्र सूत्रे यत् आस्यम् इति उक्तं खलु उच्चारणस्थानं, तस्य अर्थः अस्ति आस्यं नाम मुखे यद् उच्चारणस्थानं भवति। आस्यं नाम आस्य भवं, मुख मध्ये मुखगहरे यद् उच्चारणस्थानमस्ति तस्यैव अत्र ग्रहणमस्ति। नासिका यत् स्थानमस्ति, यमगणनानां नासिका च इति नासिकास्थानं यद् उच्यते, तत् उच्चारणस्थानं तु अस्ति नासिका उच्चारणस्थानं, किन्तु तत् आस्यं नास्ति। आस्यं नास्ति नाम मुखस्थित उच्चारणस्थानं नास्ति। नासिका यद् उच्चारणस्थानमस्ति तत् मुखात् बहिः अस्ति। अतः अस्मिन् सूत्रे किम् उक्तं? मुखे स्थित यद् उच्चारणस्थानं तस्य समानता द्रष्टव्या। तद् बहिः अस्ति चेत् तस्य अपेक्षा नास्ति। मुखस्थित उच्चारणस्थानेषु समानता द्रष्टव्या अस्ति। अतः यद्यपि गकारस्य नासिकास्थानम् अधिकं भवति, भिन्नं भवति ककारात्, तथापि नासिका तु मुखात् बहिः अस्ति खलु, मुखमध्ये नास्ति। अतः तस्य समानता नास्ति चेदपि समस्या नास्ति। तत् विहाय एव तत्र सवर्णसंज्ञा सिद्ध्यति। स्पष्टं वा? उत्तरं स्पष्टम्? आं महोदय। अत्र सूत्रे उच्चारणस्थानेन मुखस्थित उच्चारणस्थानस्यैव ग्रहणं भवति। अतः गकारस्य मुखस्थित उच्चारणस्थानं कण्ठः तु समानमस्ति। अतः तत्र सवर्णसंज्ञायां न कश्चित् बाधः। नासिकास्थानं यद् अधिकं भवति गकारस्य, तत्तु मुखात् बहिः अस्ति, तत्र अपेक्षा नास्ति तत्र समानतायाम् इति तत्र उत्तरं भवति। अतः ककारेण सह गकारस्यापि सवर्ण अस्ति इति न कश्चित् भेदः। अधुना स्पष्टं खलु? आं महोदय। तर्हि तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रस्य अर्थः अवगतः। तत्र सूत्रार्थः यद् लिखितम् अस्ति अत्र दृष्ट्वा तथैव पठतु कश्चित्। इदं सूत्रं नाम सर्वदा एव अपेक्षते। अस्तु, पठतु किमस्ति लिखितं। सुपर्णा महोदये श्रूयते? सुपर्णा महोदये श्रूयते वा? आम् महोदय। आम्, किं पृष्टं मया? महोदय पुनः एकवारं वदतु। दूरवाण्यां समस्या भवति। अस्तु अस्तु। अत्र स्लाइड् मध्ये यद् दृश्यते तत्र सूत्रे सूत्रार्थः इत्यत्र यद् लिखितमस्ति वाक्यं तद् दृष्ट्वा पठतु। किं सूत्रं पठ्यते अधुना? तुल्यस्य प्रयत्नं सवर्णम्। सूत्रार्थं पठतु। ताल्वादि स्थानम् अभ्यन्तर प्रयत्नश्च इत्येतद् द्वयं यस्य वर्णस्य येन वर्णेन सह तुल्यं भवति तौ वर्णौ परस्परं सवर्णसंज्ञौ भवतः। अस्य वाक्यस्य अर्थः अवगतः भवत्या? किं वक्तुम् इच्छति अत्र वाक्ये? आं महोदय, अवगतवती, परन्तु पुनः एकवारं
द्रष्टव्यं अस्तु, मया। तत्तु अस्ति, अवश्यं पश्यतु, परन्तु यत् पाठ्यते तद् अवगतं खलु? अन्यथा अहं पुनः वदामि, महोदय, यदि न दूरवाण्यां प्राब्लम् नेट्वर्क् जातम्, समस्या भवति वा? एतदर्थम् अहं श्रुति। अस्तु नेटवर्क समस्या नास्ति, স্ক্রিন টাচ প্রবলেম আর স্ক্রিন টাচ প্রবলেম আর মানে শুনতে পাচ্ছিলাম না। अस्तु अस्तु। शेफालीनाथ, शेफाली महोदय श्रूयते? हा, तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रस्य कः अर्थः अवगतः भवत्या? स्वभाषया वदतु। वदतु। एकवारं वदतु। अस्य सूत्रस्य अर्थः भवत्या किम् अवगतम्? श्रूयते वा? श्रूयते महोदय, अहं प्रचेष्टां करोमि किम्? हा, वदतु। अस्तु, वदतु, कः वक्तुम् इच्छति वदतु। महोदय, वदामि किम्? आमां, वदतु। ययोः द्वयोः वर्णयोः उच्चारणस्थानं ताल्वादि उच्चारणस्थानम् अभ्यन्तरप्रयत्नश्च समानं भवति। द्वयोः वर्णयोः सवर्ण सवर्ण सांज्ञकं कथ्यते। अस्तु, वाक्यं किञ्चित् तत्र त्रुटि जाता वाक्ये। तयोः वर्णयोः सवर्णसंज्ञा भवति। तयोः वर्णयोः सवर्णसंज्ञा भवति, अथवा एवं वक्तव्यं, तौ वर्णौ सवर्णसंज्ञौ भवतः। अवगतम्? नाम ककार खकार वर्णद्वयं सवर्णसंज्ञकं श्रूयताम्। ककार खकारौ सवर्णसंज्ञकौ स्तः, अथवा ककारस्य खकारस्य वा ककार खकारयोः परस्परं सवर्णसंज्ञा भवति, एवं वक्तव्यम्। अवगतम्? आं महोदय। अस्तु, कश्चित् प्रश्नः अस्ति वा अस्मिन् सूत्रे? तर्हि उच्चारणस्थानम् अभ्यन्तरप्रयत्नः इति द्वयं येषां वर्णानां समानं भवति ते वर्णाः परस्परं सवर्णसंज्ञकाः भवन्ति इति सूत्रार्थः। अत्र सूत्रे महोदय, म्यूट् न भवति। किं वदतु? भवान् कृपया म्यूट् कृतवान्, करोतु। म्यूट् कं म्यूट् करोमि? अहम् अन्म्यूट् भवामि वा? मम दूरवाण्यां म्यूट् न भवति। ओहो, अस्तु अस्तु, अहम् इतः करोमि। सुपर् न खलु? आं महोदय। अस्तु, तर्हि इति अस्ति सूत्रार्थः। तत्र अस्मिन् सूत्रे एकं वार्तिकं पठ्यते।
किं तद् वार्तिकमस्ति? वार्तिकस्य कः रचयिता? ज्ञायते खलु? वार्तिकं कात्यायनः। कात्यायनेन वार्तिकं रचितं। तत्र अस्मिन् सूत्रे एकं वार्तिकं रचितं। किं? रिल् वर्णयोर्मिथः सावर्ण्यं वाच्यम्। रिल् वर्णयोर्मिथः सावर्ण्यं वाच्यम्। अयं वार्तिकार्थः सम्यक् अवगच्छतु, यतोहि इतः परं सन्धिप्रकरणे एकस्मिन् सूत्रे अपेक्षते। रिल् वर्णयोर्मिथः सावर्ण्यं वाच्यम्। किमस्ति वार्तिकं? पठतु। वार्तिकं किमस्ति? पठतु। रि वर्णयोर्मिथः सावर्णं वाच्यम्। रिल् वर्णयोर्मिथः सावर्ण्यं वाच्यम् इति वार्तिकमस्ति। तस्य अर्थः अस्ति, वार्तिकार्थः, रि वर्णयोः अर्थात् ऋकारस्य च परस्परं, मिथः नाम परस्परं, सावर्ण्यं वाच्यं नाम ऋकारयोः परस्परं सवर्णसंज्ञा भवति इति वक्तव्यम्। अवगतम्? ऋकारस्य च परस्परं सवर्णसंज्ञा वक्तव्या। नाम वार्तिकेन ऋकारस्य च परस्परं सवर्णसंज्ञा विधीयते। किमर्थं वार्तिकेन विधीयते? सूत्रेण न सिद्ध्यति वा इति प्रश्नः भवति खलु। यतोहि इदं सूत्रेण न सिद्ध्यति। कथं न सिद्ध्यति? पश्यतु। सूत्रेण किम् उक्तम्? उच्चारणस्थानम् अभ्यन्तरप्रयत्नः समानम् अपेक्षते, तदा एव भवति। परन्तु अधुना पश्यतु, ऋकारस्य किमस्ति उच्चारणस्थानं? मूर्धा अस्ति। ऋकारस्य किमस्ति? दन्तः। अतः उच्चारणस्थानं समानं नास्ति खलु। तस्मात् तुल्यस्य प्रयत्नम् इति सूत्रानुसारेण तु रिल् वर्णयोः सवर्णसंज्ञा न सिद्ध्यति, किन्तु तयोः सवर्णसंज्ञा इष्यते। अवगतम्? तयोः सवर्णसंज्ञा वर्तते, इष्यते च। अतः कथं तत् स्यात्? तदर्थं वार्तिकं रचितं। वार्तिकेन तत्र साधयति। वार्तिकेन तत्र लिख्यते यत् रिल् वर्णयोर्मिथः सावर्ण्यं वाच्यम् इति वार्तिकमतः लिखितम्। अर्थात् ऋकारस्य च परस्परं सवर्णसंज्ञा वक्तव्या इति वचनेन एतयोः वर्णयोः परस्परं सवर्णसंज्ञा विधीयते। अवगतं किमर्थं वार्तिकम् आगतम्? यतोहि सूत्रेण तस्य प्राप्तिः नासीत्, परन्तु इष्टमस्ति, अनयोः सवर्णसंज्ञा इष्टा अस्ति, तस्मात् वार्तिकेन सवर्णसंज्ञा विहिता। किमस्ति वार्तिकार्थः? वार्तिकार्थः कः अस्ति? ऋकारः सवर्णः अस्ति। एवं वदतु। ऋकारस्य च परस्परं सवर्णसंज्ञा भवति, अथवा ऋकारौ परस्परं सवर्णसंज्ञौ भवतः। किमुक्तं वदति एकवारम्? ऋकारौ परस्परं सवर्णसंज्ञौ सवर्णसंज्ञौ भवतः, अथवा ऋकारस्य च परस्परं सवर्णसंज्ञा अस्ति, अथवा ऋकारस्य च परस्परं सवर्णसंज्ञा भवति। अथवा एवमपि वक्तुं शक्यते, ऋकारेण सह ऋकारस्य सवर्णसंज्ञा अस्ति। अवगतम्? अथवा ऋकारेण सह ऋकारस्य वा सवर्णसंज्ञा, नाम परस्परम् अस्ति। अवगतम्? अर्थात् उभौ अपि वर्णौ परस्परयोः सवर्णसंज्ञा अस्ति। तर्हि सवर्णसंज्ञा इति तु जाता, अस्य किं प्रयोजनम् इति सन्धिप्रकरणे अस्माभिः पश्यते। तत्र सन्धिप्रकरणे किमस्ति?
तत्र सवर्णसंज्ञा अत्र सूत्रे विहिता। यत्र ययोः वर्णयोः सवर्णसंज्ञा भवति तत्र किं भवति, एकस्य वर्णस्य स्थाने यत् कार्यम् उच्यते तद् तस्य सवर्णस्य स्थाने अपि भवति। अवगतं? नाम कस्मिन् अपि सूत्रे यदि ऋकारस्य स्थाने कश्चित् किञ्चित् कार्यं विधीयते तत् कुत्र भवति, ऋकारेण सह ऋकारस्य स्थाने अपि तद् भवति इति सवर्णसंज्ञायाः फलमस्ति। अवगम्यते? अथवा ऋकारस्य स्थाने किञ्चित् कार्यं विधीयते चेत् उच्यते चेत् तत् तस्य सवर्णः यत् ऋकारः अस्ति तत् स्थाने अपि भवति, तत् पृथक्तया वक्तव्यं नास्ति। अवगतम्? आं महोदय। इति अस्ति सवर्णसंज्ञायाः प्रयोजनं। किमर्थं सवर्णसंज्ञा क्रियते तत् सन्धिप्रकरणे द्रष्टुं शक्यते। अस्तु, तर्हि अद्य बहवः विषयाः पठिताः। पूर्वं तु किं किं कर्तव्यमस्ति? गृहकार्यम् उच्चारणस्थानानि अवश्यं कण्ठस्थीकृत्वा लिखितव्यानि। पुनः प्रयत्नमध्ये आभ्यन्तरप्रयत्नः अवश्यं कर्तव्यमस्ति। बाह्यप्रयत्नः अपि क्रियते चेत् अवश्यं साधु, तद् न क्रियते चेदपि आभ्यन्तरप्रयत्नः कस्य वर्णस्य किम् आभ्यन्तरप्रयत्नः अस्ति, कः आभ्यन्तरप्रयत्नः तदवश्यं पठित्वा कण्ठस्थीकरणं कर्तव्यम्। अवगतम्? पुनः तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रस्य अर्थः। अस्तु, भवताम् अटेण्डेन्स् करोमि, तिष्ठन्तु सर्वे। कश्चित् प्रश्नः अस्ति वा? प्रष्टुं शक्नोति। महोदय, विवृतं न ह्रस्वकार विवृतं प्रक्रियायां अर्थं व्याकरणस्य प्रक्रियायाम् इति शब्दस्य अर्थः कः इति वा प्रश्नः? आम्, प्रक्रिया नाम व्याकरण प्रक्रिया। अच्छा, एवं प्रयोगे नाम पश्यतु, यथा तत्र उच्यते ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं। प्रयोगे शब्दस्य कः अर्थः? प्रयोगो नाम यदा परिनिष्ठितं रूपं प्रयोगः भवति। नाम भवति यदा कश्चित् शब्दः प्रयुज्यते, भवति कञ्चित् शब्दं प्रयुज्यते, तत्र किम् अस्ति? परिनिष्ठितं रूपं खलु। तत्र प्रक्रिया सम्पन्ना खलु, व्याकरण प्रक्रिया। यथा कृष्णः गच्छति अथवा रामः आगच्छति इत्येवं प्रयोगः भवति। तत्र रामः तत्र अकारः अस्ति, अथवा कृष्णः तत्रापि अकारः अस्ति। तर्हि अयम् अत्र प्रयोगे भवती यद् उच्यते, भवती यद् वदति तत् प्रयोगः खलु, सः प्रयोगः अस्ति, व्यवहारः। अथवा लिख्यते चेदपि प्रयोगः नाम केवलम् उच्चारणं नास्ति, उच्चारणं लेखनं वा। यथा वाक्यं लिख्यते, यथा रामः विद्यालयं गच्छति, एवं प्रयोगः लेखनम् उच्चारणं वा, उभयथापि प्रयोगः भवति, प्रयोगः। तर्हि तादृशे प्रयोगे यः अकारः आगच्छति सः अकारः किमस्ति? संवृतमस्ति। किन्तु प्रक्रियादशायां नाम यथा रामः इति शब्दस्य सिद्धिदशायां कथं भवति? तत्र राम इति प्रातिपदिकं, ततः सुप्रत्ययः इति एवं प्रक्रिया अस्ति खलु, व्याकरणप्रक्रिया। तत्र प्रक्रियादशायां तु तस्य विपरीतमेव। स्पष्टमधुना? आं महोदय। अतः अकारस्य अस्माभिः यत् अकारः प्रयुज्यते, लिख्यते वा, तस्य तु संवृतं प्रयत्नः एव सामान्यः। अस्तु,
पुनः पुनः सर्वान् पृच्छामि यद् वर्गद्वयं जातं तत्र पाठः अवगम्यते वा, नाम तत्र सारल्येन भवति अथवा इतोपि सारल्येन वक्तव्यमस्ति वा, अवश्यं वदतु। अस्तु, संस्कृतं तु अवगम्यते एव सर्वैः। पुनः संस्कृतेन वक्तव्यमस्ति, अन्यथा किं न भविष्यति। संस्कृतेन अवश्यं वक्तव्यम्, अवगतम्। अतः यत्र सन्देहः भविष्यति अवश्यं पृच्छतु, वारंवारं पृच्छतु, परन्तु संस्कृतेन सम्भाषणं कर्तव्यमस्ति। अवगतं सर्वैः? अस्तु, अद्यतनवर्गः एतावत्। नमो नमः।